व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशुभिप्लावयन्माम् आविर्भूयाद्दनगमहिमा मानसे वागधीश। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य प्रथमपादस्य विचारः चलति। अद्य ख्यात्यात्परस्य अतोरोरप्लुतादप्लुते इत्यनयोः सूत्रयोः व्याख्यानं जायमानं विद्यते। तत्रादौ पश्यामः वयं काशिकाग्रन्थं। काशिकाकारः एतद्विषये किं कथयति? तत्र तावत् ख्यात्यात्परस्य इति सूत्रविषये काशिकाकारः सम्यक् व्याचक्षाणः कथयति। एतस्मिन् सूत्रे ङसिङसोश्च इत्यस्मात् सूत्रात् ङसिङसोः इत्यस्य अनुवृत्तिर्भवति। एवं ऋत उत इत्यस्मात् सूत्रात् उत इत्यस्य च अनुवृत्तिर्भवति। ख्यात्यादिति अत्र खी शब्दयोः ती शब्दयोश्च बोधकः भवति। तेन अत्र ह्रस्व खि ति इति शब्दौ दीर्घ खी ति इति शब्दौ तौ च कथं स्यातां कृतयणादेशौ स्याताम्। कृतयणादेशयोरेव इदं ग्रहणं, यतोहि ख्यात्यात् इत्यत्र यणिसति तस्य ग्रहणं कृतं वर्तते। फलतः ह्रस्वखिति शब्दाभ्यां दीर्घखीति शब्दाभ्यां कृतयणादेशाभ्यां परस्य ङसिङसोः अकारस्य उकारादेशः भवति इति सूत्रार्थः निष्पद्यते। यदात्र प्रयोगः सख्युरागच्छति, अत्र सख् शब्दात् अत्र ङसि प्रत्ययः पंचमी पंचमी एकवचने, तेन सखि ङसि इति भवति। अनुबन्धरूपे सखियस्। अत्र घी संज्ञा न भवितुमर्हति, असखि इति निषेधस्य तत्र सत्त्वात्। फलतः अत्र इको यणति यण्कार्यं जायते। अनन्तरं ख्यात्यात्परस्य इत्यनेन ङसः अकारस्य अर्थात् अस् इति अकारस्य उत्वे अत्र सख्युस् इति भवति। सकारस्य ऋत्वे विसर्गे च कृते सख्यु इति सिद्ध्यति। एवं सख्युस्सम् इत्यत्र षष्ठ्यन्तस्य रूपं वर्तते। पत्युरागच्छति इत्यत्रापि ङसि विभक्ति पंचमी एकवचनम्। अत्रापि यणिसति, अत्र यणः परस्य ङसः अकारस्य ङसि अत्र उत्वं भवति। तेन पत्युः आगच्छति भवति। एवमेव पत्युः स्वम् इत्यत्र षष्ठी विषय वर्तते। दीर्घखी शब्दस्य उदाहरणं किं वर्तते? एतत् उदाहरणद्वयं यद्दत्तं सख् शब्दस्य पति शब्दस्य, तत् ह्रस्वखी शब्दस्य ह्रस्वखी शब्दस्य ह्रस्वति शब्दस्य उदाहरणम्। अधुना दीयते दीर्घखी शब्दस्य दीर्घति शब्दस्य। अत्र खी शब्दस्य उदाहरणं खेन सह वर्तते इति सखः।
अत्र किमस्ति, अत्र खन इति धातोः अत्र खः इति भवति, खनति इति खास, खेन सह वर्तते इति सखः, सखम इच्छति इति विग्रहे यदा सुपात्मनः क्यच इति सूत्रेण क्यच प्रत्ययः भवति तदा सखीयति भवति, सखीयते इति भवति, उभयं भवति। अत्र क्युप् प्रत्यये कृते सति सखी इति रूपं जायते। अस्माद् ngसि ngसोः यणि सति सख्यस् सख्युस् इति रूपं भवति, सख्युः इति। एवं त्रिशब्दस्यापि लूनम् इच्छति इति लुनीयति, लुनीयति इति लुनीयते अत्र क्युप् प्रत्यये लुप्तो लुन्युः आगच्छति, लुन्युः सम इति भवति। अत्र लुनी इत्यत्र वस्तुतः तकारः वर्तते, न तु नकारः, किन्तु अत्र निष्ठा तकारस्य नकारे सति लुनी इति भवति, ङीसि प्रत्यये कृते सति, क्षमताम्, अत्र इत्वे लुनीयत् इति रूपे अत्र लुनी इति भवति, लुनीः यणि सति लुन्युः इति भवति। निष्ठा नत्वस्य पूर्वत्र सिद्धम् इति असिद्धं भवति यदा अत्र ख्यात्यात् परस्य इति सूत्रस्य प्रवृत्तिर्जायते, तेन सह ति इत्येव पश्यति न तु नि इति पश्यति इति तात्पर्यमत्र बोध्यम्। बिर्गतनिर्देशादेव न भवति, अतिसखेरागच्छति, सेनापतेरागच्छति अत्र न भवति। कथमिति? अत्र कृतयणादेशस्य ग्रहणं भवति। सेनापति अतिसखी इत्यत्र कृतयणादेशः, अत्र खी नास्ति, ति नास्ति, अतः अत्र प्रवृत्तिर्न भवति। सखी शब्दस्य केवलस्य घी संज्ञा प्रतिषिध्यते, न तदन्तस्य। अतः अत्र अतिसखी इत्यस्य निषेधः न भवति। पतिशब्दस्य समासे घी संज्ञा भवति इति पतिसमास एव इति सूत्रमेव वर्तते। सखी शब्दस्य अपि केवलस्य सखी शब्दस्य घी संज्ञा न भवति, असखी इति निषेधः सत्त्वात्, किन्तु समस्तस्य अतिसखी शब्दस्य तत्र घी संज्ञा भवितुमर्हति, तेन अतिसखेः आगच्छति इति रूपं जायते। एवं काशिका ग्रंथे तत्सूत्रस्य व्याख्यानं वर्तते। अधुना वयम् अत्र पश्यामः भाष्यग्रन्थम् एतस्मिन् सूत्रे कीदृशः विचारः वर्तते। भाष्यकारः कथयति किमिदं ख्यात्यात् इति। ख्यात्यात् इत्यस्य रूपस्य तात्पर्यं किमस्ति? तदा उच्यते सखिपत्योर्विकृतग्रहणं, सखि शब्द घटकस्य खि इत्यस्य, ति शब्द घट पति शब्द घटकस्य ति इत्यस्य यद विकृत रूपं नाम कृतयणादेश रूपं, तस्य अत्र ग्रहणं वर्तते। किं पुनः कारणं विकृतयोः सखिपत्योर्ग्रहणं क्रियते, न सखपतिभ्याम् इत्येव उच्येत। अत्र सखिपति इति शब्दयोः एव प्रयोगः अत्र स्यात्। किमर्थम् अत्र विकृतनिर्देशः इति प्रश्नः जायते। एतद्विषये अत्र उच्यते, यतोहि अत्र सखिपति विषये एवं सूत्रेषु प्रयोगः यथा सख्युर्यः इति प्रयोगः वर्तते। पत्युर्नो यज्ञ संयोगे इत्यत्र पत्युः इति प्रयोगः दृष्टः वर्तते। तेन एवं रूपेण निर्देशात् अत कृतयणादेशयोरेव अत्र ख्य तत्र खिति इत्यनयोः ग्रहणं वर्तते। अतएव उच्यते अत्र न हि सखिपतिभ्याम् इत्येव उच्यते, अर्थात् विकार निर्देशे क्लेशेन तयोः प्रतिपत्ति साक्षात् निर्देशे स्पष्टावगति, अतः पृथक् पृथक्तया सखिपति शब्दयोः ग्रहणमत्र करणीयं स्यात्। उच्यते नैव शक्यम्, करीयांश्चैव निर्देशः स्यात्। यदा अनयोः शब्दयोः ग्रहणं स्यात् तर्हि अत्र किं स्यात्? अत्र गरीयान् निर्देशः स्यात्। इह च प्रसज्येत अतिसखेः आगच्छति, अतिसखेः सोम अत्रापि स्यात्।
प्रातिपदिकग्रहणे अत्र तत्र तदन्तस्यापि ग्रहणं स्यात्। तेन सखिशब्दस्यापि सख्यन्तशब्दस्य तेन अतिसखेः आगच्छति इत्यत्रापि स्यात्। इह न स्यात् सखीयते इति सखीः, अत्र न स्यात्। पत्युः इत्यत्र लुनीयते अप्रत्ययः लुन्युः पुन्युः इत्यत्र न स्यात्। एतदर्थम् अत्र तादृशग्रहणं कृतं वर्तते। अत्र कैयटः अतिसखे इति विषये कथयति। असखी इति द्विसंज्ञा प्रतिषेधो न भवति ग्रहणवता प्रातिपदिकेन तदन्त विधि प्रतिषेधात् केवलस्य सखिशब्दस्यैव प्रतिषेधः भवति, तदन्तस्य प्रतिषेधः न भवति। सखीयते इत्यत्र विद्यमानं खम् अस्य इति सखः तम् इच्छति आत्मानम् इति क्यच्च इत्थं सति सखी इति रूपं भवति। लुन्युः इत्यत्र लूनम् इच्छति इति क्यच् लुनीयत इति भवति। पूर्वत्रासिद्धे नत्वस्य असिद्धत्वात् अत्र त्य शब्दः दृश्यते, अतः इत्थम् उक्तं वर्तते। कैयटः किञ्चित् अत्र विचारयति। सखीयादिभ्यः क्युपि कृते अल्लोपयलोपयोश्च अलोपस्य स्थानिवद्भावात् इको यणचि इति ईकारस्य यणाभाव्यं तत्कृते यलोपे स्थानिवत्व निषेधात् आदिष्टा दचः पूर्वत्वा स्थानिवत्वा प्रसंगाद्वा लोपो वर्विति यलोपः प्रसंगः ततः सखी इत्यादि रूपाणि निषिध्यन्ति इति कश्चन तत्र कथितवान्। तदा तत्र समाधानमपि दत्तं कौ लुप्तं न स्थानिवत्, अर्थात् कि प्रत्यय परे यस्य लोपः भवति तस्य स्थानोद्भावः न भवति। एवं रूपेण अत्र कल्पितवान् अत्र कैयटः, तस्य विषये समाधानं कृतवान्। अत्र यः प्रयोगः वर्तते अत्र अतिक्रान्तः सखा येन इति अतिसखी इति विषये कैयटः प्रतिपादनवान्। तथा एतद्विषये नागेशः कथयति अतिक्रान्तः सखा येन इति बहुव्रीहि समासः यद् भवान् कथयति सः समासः अत्र तथा न भवितुमर्हति। इदं चिन्त्यम्। यस्येति च इति सूत्रभाष्य प्रामाण्येन तदन्तेपि घीसंज्ञा निषेधेन तत्र गुणा प्राप्तेः, अतः तदन्तेपि न स्यात्। यस्येति सूत्रत्र भाष्ये तत्र उक्तं वर्तते। तस्मात् सखीयति अतिक्रान्तः इति विग्रहः इत्येव करणीयः। एवं च समासान्त विधौ लिंग विशिष्ट परिभाषाभावस्य सूत्र भाष्ये उक्तत्वेन अत्र राजः सखिभिः टच इति सूत्रेण समासान्त टच प्रत्ययस्य प्रसक्तिर्न भवति। उत्सर्जन ह्रस्वत्वे च सखि शब्दत्वम् अत्र लाक्षणिकत्वात् च तस्य न घीसंज्ञत्व प्रतिषेधः। प्रकृतभाष्यं तु लक्षण प्रत्ययोक्त परिभाषाम् अनाश्रित्य प्रवृत्तं वर्तते इति अत्र ज्ञातव्यं वर्तते। भीत विशेषणानाश्रयणात् अत्र विहित विशेषणस्य अनाश्रयणं नास्ति। न च परस्य इत्यनेन विरोधात् भीत विशेषणा संभवः इति कश्चन वदति। तदा उच्यते सखिपतिभ्यां विहित गसादे रति इत्यर्थे पूर्वपरयोः इति निवृत्य परस्यैव आदेशलाभार्थं तत्सत्त्वेन तद्विरोधाभावात्, अर्थात् अत्र उकारः यः भवति सः केवलं परस्य अकारस्य उकारः भवति, पूर्वपरयोः स्थाने न भवति। यथा गसोसितेन पूर्वरूपः भवति इति बोध्यम्। तदाश्रयणे प्रतिविदुक् परिभाषाश्रयणे च दोषः इति एवं रूपेण अत्र प्रतिपादितम्। इत्थं महान् विचारः सञ्जातः ख्यात्यात् सूत्रे भगवता भाष्यकारेण। सः विचारः कृतः, कैयटेन कृतः, नागेशेनापि कृतः। अत्र एतद्विषये अत्र अतोरोरप्लुतादप्लुते इति अपरं सूत्रं वर्तते, यस्य विषये काशिकाकारः वदति अति इति उत इति च वर्तते।
ऋत उत इत्यस्मात् उत इत्यस्य अनुवृत्तिर्भवति। एवं एङ्गः पदान्ता दति इत्यस्मात् सूत्रात् अति इत्यस्य अनुवृत्तिर्भवति। तेन अकारात् अप्लुतात् उत्तरस्य रोह रेफस्य उकारानुबन्ध विशिष्टस्य रेफस्य उकारानुबन्ध विशिष्टस्य किं भवति? अप्लुते अकारे परे, अप्लुते अकारे परे अत्र किं भवति? उकारादेशः भवति। कुइत्यस्य उकारः भवति। यथा वृक्षोत्र प्लक्षोत्र, वृक्षस अत्र प्लक्षस अत्र, अत्र सकारस्य ऋत्वे अतोरोरप्लुतादप्लुते इति सूत्रेण उकारसंज्ञा विशिष्ट रेफस्य अत्र उत्त्वे गुणे वृक्षो अत्र प्लक्षो अत्र एङ्गः पदान्ता दत् इति सूत्रेण पूर्वरूपे सति वृक्षोत्र प्लक्षोति इति प्रयोगो सिद्ध्यता। भोगो अघो पूर्वस्य योषि इत्यस्मिन् प्राप्ते अत्र उत्तम विधीयते। यतो हि तस्य प्राप्तिर्भवति तथापि अत्र उत्तम विधीयते। ऋत्वस्य आश्रयणात् पूर्वोत्तरा सिद्धम् इति असिद्धं न भवति। ऋत्वस्य आश्रयणात् पूर्वोत्तरा सिद्धम् इत्यस्य प्रवृत्तिर्भवेत् तेन असिद्धता इत्यस्य न सिद्ध्यति। यतो हि ऋत्वम् अनूद्य अत्र उत्वस्य विधानं वर्तते। अतः अतोरप्लुतादप्लुते इति सूत्रस्य यदा प्रवृत्तिर्भवति तदा अत्र किं स्यात्? यतो हि ससजुषोरुः इति यत् सूत्रं वर्तते येन अत्र ऋत्वस्य विधानं भवति, तद्विषये अत्र कथनीयं वर्तते यत् तत्र तत् सजसोरु इति सूत्रेण कृतं यत् ऋत्वं तत् सिद्धं न भवति। अतोरप्लुतादप्लुते इति दृष्ट्या भोगो पूर्वस्य योषि इति सूत्रदृष्ट्या कथमिति? अत्र ऋत्वम् अनूद्य अतोरोरप्लुतादप्लुते इति सूत्रस्य भो भगो अगो अपूर्वस्य योषि इति सूत्रस्य च विधाना इति बोध्यम्। यतो हि भोगो पूर्वस्य योषि इत्यस्य विषयेषु तथा नास्ति। यतो हि भोगो पूर्वस्य इति योषि इति सूत्रम् अष्टमाध्याये तृतीयपादे वर्तते, किन्तु अतोरोरप्लुतादप्लुते इति सूत्रं तत्र षष्ठाध्यायस्य प्रथमपादस्य सूत्रं वर्तते। तद्दृष्ट्या सौसौरुः इति यत् सूत्रम् अष्टमाध्यायस्य द्वितीयपादसूत्रं वर्तते तदसिद्धं भवितुमर्हति, किन्तु तदसिद्धं न भवति। कथं? ऋत्वम् अनूद्य उत्वस्य विधानस्य तत्र सत्त्वात् तेन तस्य असिद्धता न भवति। किन्तु यदा भोगो पूर्वस्य योषि इत्यस्य प्रवृत्तिर्वर्तते इत्थमुच्यते तदा अत्र स्थितिः तथा न भवितुमर्हेत्। एवं रूपेण अत्र प्रतिपादितवान् काशिकाकारः। ऋत्वस्य आश्रयत्वात् पूर्वसिद्धम् इत्यसिद्धं न भवति। अत इति किम्? अतोरोरप्लुता इत्यत्र अतः इत्यस्य कथनं वर्तते? अकारात् ह्रस्वकारात् अप्लुतात् उत्तरस्य रेफस्य रु भवति। उच्यते अग्निरत्र, अत्र ई वर्तते, अकारः नास्ति, अतः एतस्य आह्वानं न भवति। एवं तपर्करणं किमर्थं वर्तते? अतः इति तपर्करणं ह्रस्वाकारात् परः यः ह्रस्वाकारात् अप्लुतात् अकारः परः अकारात् परः यः सः तस्य यः रुः तस्य उ भवति। अत्र वृक्षा अत्र वृक्षा स अत्र इत्यपि रु वर्तते, किन्तु स रु तत्र ह्रस्वकारात् परः नास्ति, अपि दीर्घाकारात् परः वर्तते। फलतः अत्र भोगो अतो भोगो पूर्वस्य योषि सूत्रेण
तस्य रु इत्यस्य स्थाने यकारादेशः पुनः तस्य लोपः। अत्र तत्र सूत्रं वर्तते लोपविधायकं लोपः शाकल्यस्य सूत्रेण वृक्षा अत्र इति रूपं जायते। सानुबन्धग्रहणं किम्? अत्र सानुबन्धस्य ग्रहणम् अर्थात रेफस्य ग्रहणं भवति, किन्तु उकारसंज्ञा विशिष्टस्य रेफस्य तेन स्वर अत्र रेफः वर्तते, किन्तु उकारसंज्ञा विशिष्टरेफः नास्ति, स्वतन्त्रः रेफः एव वर्तते। अतः तस्य स्थाने उत्तमं न भवति अकारात् परादपि। स्वरत्र प्रातरत्र तत्र स्वर प्रातर सनुतर एवं रूपेण एतेषाम् अव्ययानां पाठः वर्तते। एते अव्ययशब्दाः रेफान्तः वर्तन्ते न तु सकारान्तः। एवम् अत्र उक्तमस्ति। अप्लुतात् इति किम् इति प्रश्नः भवति। अप्लुतात् अतः परस्य रोः उः स्यात् इति भवति इति जय श्री राम। अस्य उत्तरम् अत्र दत्तं वर्तते। अत्र किम् अत्र वर्तते? तत्र अति इति पूर्वम् अति इति अर्थात् वृक्ष इः इति वर्तते। वृक्ष इः इत्यस्य इकारः वर्तते, अतः अत्र उत्तमं न भवति। अर्थात् अतोरोप्लुतादप्लुते इति सूत्रेण उत्तमं न भवति। यकारः भवति तस्य च लोपः भवति, तस्यापि तपरत्वात् न भवति। अत्र वृक्ष आश्रितः अत्रापि तथैव वर्तते। अप्लुतात् इति किं? सुश्रोता अत्रन्वसि। अत्र सुश्रोता इत्यत्र तकारः सः प्लुतः वर्तते, ततः परस्य रो उ न भवति। अप्लुत इति किं? तिष्ठतु पय आश्विन्। अत्र तिष्ठतु इति पूर्वपदम् अत्र वर्तते। तत्र अत्र किमस्ति? सुश्रोता अत्र न्वसि। अत्र अप्लुतात् परः अत्र रुः रेफः नास्ति, अपितु प्लुतात् परः तत्र प्रवर्तते। अप्लुति इति किम्? अप्लुते इति परिभवति। तिष्ठतु पय आश्विन्। तो पया स आश्विन् इति वर्तते। सकारस्य रूपं वर्तते, सर्वमपि अस्ति, किन्तु आश्विन् इत्यत्र प्लुते अकारे परे वर्तते। अप्लुते अकारे परत्वं नास्ति इति कृत्वा अत्र कार्यं न भवति। तेन अत्र एवं रूपेण अत्र विधानं न भवति। अतोरोप्लुतादप्लुते इति सूत्रेण अत्र प्लुतस्य असिद्धत्वात् उत्तमं प्राप्नोति अप्लुतादप्लुते इत्युच्यते। अर्थात् अप्लुतात् अप्लुते परे उत्तमं भवति, अन्यथा न भवति। तो एवम् एतस्य समाधानम् अत्र काशिकाकारेण विहितम्। अधुना अतोरोप्लुतादप्लुते इति सूत्रस्य भाष्यग्रन्थं पश्यामः। भाष्यकारः अत्र कीदृशं विवेचनं करोति? सः कथयति किमर्थम् अप्लुतात् अप्लुतः अप्लुते इत्युच्यते। अप्लुतात् अप्लुते परे इति कथनस्य कः आशयः? किमर्थम् उच्यते? एतस्य भावं कथयति कैयटः। प्रकृतिभावविधानात् ज्ञापकात् स्वरसन्धिप्रकरणे प्लुतस्य सिद्धान्तत्वात् तपरकरणेन नैव निपातनादिकं भवितुमर्हति। एवम् अत्र चिन्तितम्। अतएव अत्र उच्यते प्रकृतिभावविधानात् ज्ञापकात् स्वरसन्धिप्रकरणे प्लुतस्य सिद्धत्वात् तपरकरणे नैव उत्तमम् अत्र निवारितं स्यात् इति मत्वा अत्र प्रश्नः भवति किमर्थम् अप्लुतादप्लुते इत्युच्यते। तद्विषये समाधानं वदति भाष्यकारः। प्लुतात् परस्य प्लुते वा परतः महाभूत, अर्थात् प्लुतः परः यः रुः भवति, अथ च प्लुते परे यः रुः वर्तते तस्य स्थाने अत्र किं नाम
अतोरप्लुताद प्लुते इत्यसूत्रस्य प्रवृत्तिर्न भवेत् इत्येवं रूपेण एतस्य स्वरूपं वर्तते। एवं प्लुते परतः तिष्ठतु पय अग्निदत्त अत्र प्लुते परे वर्तते अग्निदत्त अत्र अ इति प्लुत्करणं वर्तते उच्यते अतः इति। तो एवं प्लुतात् परस्य प्लुते वा परतः मा भूत् एतदर्थम् अत्र अप्लुतात् अप्लुते इत्युक्तम्। प्लुतात् परस्य इति विषये अत्र उच्यन् सुश्रोत अत्र अन्वसि इति उदाहरणं जय श्री राम। एतत् उदाहरणं काशिकायां विचारितमेव। एवं प्लुते परतः तिष्ठतु पय आग्निदत्त इत्यपि तत्र विचारितं, तथैव अत्रापि वर्तते। अतः अति इत्युच्यते अप्लुतात् अतः परस्य अप्लुते अति परे। एतस्य कथनस्य कः आशयः, कः प्रसङ्गः प्लुतात् परस्य प्लुते वा परतः इति प्रश्नः पुनः जागर्ति। तदा उच्यते असिद्धः प्लुतः तस्य असिद्धत्वात् प्राप्नोति। प्लुतः असिद्धः भवति ऋत्वे कर्तव्ये, ऋत्वस्य रेफस्य ऋत्वस्य स्थाने उत्वे कर्तव्ये अत्र सिद्धं भवति प्लुतम्। असिद्धः प्लुतः तस्य असिद्धत्वात् प्राप्नोति। यदा प्लुतः असिद्धः भवति तर्हि अत्र अप्लुतात् अतः परस्य यः सकारः तस्य रूः तत्र तस्य रोः स्थाने अत्र उः स्यात् इति भवितुमर्हति। उच्यते अत्र एतद् विषये उच्यते असिद्धः प्लुतः तस्य असिद्धत्वात् प्राप्नोति। असिद्धः प्लुतः तस्य असिद्धत्वात् तत्र तात्पर्यं किं वर्तते एतस्य असिद्धः प्लुतः तस्य सिद्धत्वात् प्राप्नोति। तात्पर्यम् एवं वर्तते प्रकृतिभावे एव सिद्धः प्लुतः। तत्र प्रकृतिभावः भवति। यतोहि सूत्रं वर्तते प्लुत प्रगृह्य अचि नित्यं प्लुतात् अचि परे प्रगृह्य भवति। एवं अत्र वर्तते अथ अप्लुतात् अप्लुते इत्युच्यमानेऽपि यावता असिद्धः प्लुतः कस्मादेव अत्र न प्राप्नोति। अप्लुतात् प्लुते इत्युच्यमानेऽपि यावता प्लुतः यदा सिद्धः भवति तत्र कस्मात् कारणात् असिद्धे प्लुते अप्लुतादतः परस्य इति स्थितिर्जायते तेन अत्रापि उत्तमं स्यात्। उच्यते अप्लुतभाविनः अप्लुतभाविनीत्येवमेतद् विज्ञायते। अर्थात अप्लुत भावी यह वर्तते तस्मात् अतः परस्य सकारस्य यह रु तस्य तस्य उ इति भवति। एवमेव अप्लुत भाविनी ह्रस्वे अकारे परे इति तस्य अर्थः भवति। तेन दोषः न जायते। अत्र उच्यते नैतदस्ति प्रयोजनम्। एतत् प्रयोजनं न भवितुमर्हति। कथं सिद्धः प्लुतः स्वरसन्धिषु स्वरसन्धि विषये प्लुतः सिद्धः भवति सः सिद्धः न भवति। प्रश्नः भवति कथं ज्ञायते यत् स्वरसन्धि विषये प्लुतः सिद्धः भवति। तदा उच्यते यदयं प्लुतः प्रकृत्य इति प्लुतस्य प्रकृतिभावं शास्ति तेन ज्ञायते यत् स्वरसन्धि विषये प्लुतः सिद्धः भवति। यतो हि सतो हि कार्येण कार्येण भवितव्यम्। यावत् प्लुतः न स्यात् तावत् प्लुतम् उद्दिश्य अत्र प्रकृतिभाव विधानं कथं भवितुमर्हति। अनेन ज्ञायते यत् प्लुतः स्वरसन्धि विषये सिद्धः भवति। अतएव अत्र भाष्यकारः कहते यदयं प्लुतः प्रकृत प्लुतः से प्रकृतिभावं शास्ति सतो हि कारिणः कार्येण भवितव्यम्। अनेन ज्ञायते यत् प्लुतस्य श्रवणं यत्र क्रियते यत्र तादृशं स्वरूपं तद्विषये यदा स्वरसन्धिकार्यं क्रियते तत्र असिद्धत्वं तस्य भवति इत्यनेन ज्ञायते। नैतदस्ति प्रयोजनं सिद्धः प्लुतः स्वरसन्धि कथं ज्ञायते यदं प्लुतः प्रकृत्य इति प्लुतस्य प्रकृतिभावं शास्ति सतो हि कारिणः कार्येण भवितव्यम्। यदा कार्य वर्तते तदैव तत्र कार्यं स्यात् अन्यथा कथं भवितुमर्हति। अत्र कश्चन एकः तस्य मतम् तत्र
उपस्थापयति कात्यायनः। स कथयति अप्लुतात् अप्लुत वचने अकार हसोः समान पदे प्रतिषेधः। अर्थात अप्लुतात् अप्लुत वचने यथा अप्लुतात् अकारात् अप्लुते अकारे परे एवं रूपेण विचारः चलति। तत्र कार्यं किं करणीयमस्ति? अप्लुतात् अप्लुवचने अकारदृशोः अत्र किं करणीयं? समान पदे प्रतिषेधो वक्तव्यः। समान पदे इत्यस्य प्रतिषेधो वक्तव्यः। यथा पयोट है, तो एवं अत्र अप्लुतात् अप्लुत अकार हसोः समान पदे प्रतिषेधो वक्तव्यः। पयोट पयोद इत्युदाहरणम् अत्र दत्तं भवति, स सिद्धः भवति। पयः अटति इति पयोट एवमेव तत्र कारणं किमत्र एतस्य वर्तते यत् इत्थम् अत्र विचारः प्रवृत्तः। तत्र उत्तु प्रतिषेधस्य प्रतिषेधः इत्यर्थः। अत्र अकार हसोः यत् कथनं वर्तते अकार हसोः समान पदे प्रतिषेधः। तो अत्र अकार हसोः समान पदे प्रतिषेधः कथं वक्तव्यः? उत्त प्रतिषेधस्य प्रतिषेधः उत्तस्य यः प्रतिषेधः वर्तते तस्य प्रतिषेधः तथा जय श्री राम। ततः उत्त्वे कृते आदिगुणः एङः पदान्तादि पूर्वैकदेशः स्यात्। तो एवं एतदर्थम् एतत् कार्यं कृतं वर्तते। इत्थमत्र विचारः प्रवर्तितः भगवता भाष्यकारस्य। अग्रे तावत् वार्तिकं वर्तते न वा बहिरङ्गलक्षणत्वात् न वा वक्तव्यम्। एतस्य कथनस्य आवश्यकता नास्ति। किं कारणं? बहिरङ्गलक्षणत्वात्। तत्र बहिरङ्गत्वं वर्तते। कः बहिरङ्गः कः अन्तरङ्गः? बहिरङ्गः प्लुतः, अन्तरङ्गः अन्तरङ्गम् उत्तम उत्तम अन्तरङ्गं बहिरङ्गः प्लुतः। प्रसिद्धं बहिरङ्गम् अन्तरङ्गे अत्र उत्तकार्यमेव बलवत् भवति इति उत्तम सिद्ध्यति। अग्रे उच्यते असिद्धं बहिरङ्गम् अन्तरङ्गे। अन्तरङ्गे कार्य कर्तव्ये बहिरङ्गम् असिद्धं भवति। अत्रैव विषय विचारः प्रवर्तते अग्रे। न वा बहिरङ्गलक्षणत्वात् न वा वक्तव्यं। किं कारणं? बहिरङ्गलक्षणत्वात्। बहिरङ्गः प्लुतः अन्तरङ्गम् उत्तम असिद्धं बहिरङ्गम् अन्तरङ्गे। अर्थात् अत्र उत्त्वे कर्तव्ये बहिरङ्गः प्लुतः असिद्धः भवति तत्र प्राप्नोति। यहापि तर्हि प्राप्नोति सुश्रोता अत्र न्वसि। जय श्री राम। अत्र उच्यते अन्तरङ्गः अत्र प्लुतः बहिरङ्गम् उत्तम। अत्र वैपरीत्यं दृश्यते। अत्र बहिरङ्गं यत् वर्तते तद् यत् वर्तते तस्य स्वरूपं तत्र किं भवति? अत्र उच्यते अत्र बहिरङ्गः प्लुतः अन्तरङ्गः उत्तम। एतस्मिन् विषये उच्यते यहापि तर्हि प्राप्नोति सुश्रोता अत्र न्वसि। अत्र उच्यते अन्तरङ्गः अत्र प्लुतः बहिरङ्गम् उत्तमम्। अतः अत्र किं भवति? अत्र प्लुतः एव भवति, उत्तमं न भवति। क्व पुनः हि अन्तरङ्गः प्लुतः क्व वा बहिरङ्गम् उत्तमम्? उत्तमं वा अन्तरङ्गं प्लुतो वा बहिरङ्गः इति तु विपरीतकथनं दृश्यते। कुत्रापि उत्तम अन्तरङ्गं भवति, कुत्रचित् तत्र प्लुतः अन्तरङ्गः भवति। किमत्र प्रवर्तितं वर्तते? एतत् आह अन्तरङ्गः प्लुतः बहिरङ्गम् उत्तमम्। क्व पुनः हि अन्तरङ्गः प्लुतः क्व वा बहिरङ्गम् उत्तमम्?
उत्तम वा अंतरंगम प्लुतो वा बहिरंगः इतद् विषय उच्यते वाक्यांतस्य वाक्यादौ अंतरंगः प्लुतः। अर्थात वाक्यांतम आदाय वाक्यादौ यावत् तो एवं एतद् विषय उच्यते यत वाक्यांतस्य वाक्यादौ अंतरंगः प्लुतः। यदा वाक्यांते भवति कार्यम् अथवा वाक्यादौ भवति तदा सः प्लुतः अंतरंगः भवति, तत्र उत्तम बहिरंगम भवति। किंतु समान वाक्ये पदान्तस्य पदादौ उत्तम अंतरंगम बहिरंगः प्लुतः, उत्तम अंतरंगम भवति बहिरंगः प्लुतः वर्तते। तो एवं एतद् विषय उच्यते यदा समान वाक्य भवति तदा पदान्तस्य पदादौ उत्तम अंतरंगम प्लुतः बहिरंगः भवति। प्रश्नः भवति किं कारणं, किं पुनः कारणं बहिरंगम उत्ते हेतुर्विपदिश्यते न पुनः असिद्धत्व विषये। जिते यथैव हयं बहिरंगः एवं असिद्धोपि भवति, एवं मन्यते असिद्धः प्लुतः आश्रयात् सिद्धो भवति। यः प्लुतः सिद्धः सः आश्रयात्, यतो हि अत्र तस्यैव स्थाने कार्यं जाति इति कृत्वा सः सिद्धः भवति। अथवा यस्यां न प्राप्तायां परिभाषाम् उत्तम आरभ्यते सा आश्रया सिद्धा भवति। इत्थम् एतस्य व्याख्यानं कृतमस्ति। प्रश्नः भवति कस्यां न प्राप्त कस्याम् अवश्य प्राप्तायाम् एतस्य आरम्भः भवति। तदा उच्यते असिद्ध परिभाषायाम् अयं दोषः वर्तते। एवं उच्यते बहिरंग परिभाषायां पुनः प्राप्तायाम अप्राप्तायां च। अर्थात बहिरंग परिभाषा या वर्तते तत्र किमस्ति यत् बहिरंग परिभाषायां पुनः प्राप्तायाम अप्राप्तायां च उभयत्र असिद्ध परिभाषायाम् इत्यस्य विषयत्र प्रवर्तते। फलतः एतत् सिद्धं वर्तते यत् तद् विषयस्य प्लुतस्य सिद्धत्वात् अत्र सिद्धा इति उक्तं वर्तते। अनाश्रयणमुक्तस्याः अत्राभिमतमेव। अतः येषां स्वरूपम् अत्र ज्ञायते, येन विधानेन कार्यं जायते तद्विषये अपि आगन्तव्यं, तस्य विषये चर्चा करणीया स्यात्, तस्य विषये समाधानमपि स्यात्। एवं भाष्यकारस्य विचारः वर्तते। अतएव उच्यते भाष्यकारः यस्यां अवश्य प्राप्तायां परिभाषायाम् उत्तम आरभ्यते सा परिभाषात्र आश्रयात् सिद्धा भवति। कथं कस्यां न प्राप्तायां असिद्ध परिभाषायां न प्राप्तायाम् अत्र विषय। अतः अंतरंग बहिरंग परिभाषायां पुनः प्राप्तायां अप्राप्तायां च कार्यं भवति। एवं अत्र विचारः सञ्जातः। एतद् विषये यद् भाष्यकारः उक्तवान् आश्रयात् सिद्धा सा स्यात् तद्विषये अत्र कथयति। अत्र कैयटः अप्लुतादप्लुते इति प्रसेधाश्रयण सामर्थ्यात् पूर्वत्रासिध्यम् इत्येतत् असिद्धत्वं प्रत्यासत्या बाधते। एवं तद्विषये उच्यते अत्र आश्रया सिद्ध अर्थात अप्लुतात् अप्लुते विषेधाश्रयणात् पूर्वत्र सिद्धम् इत्येतत् असिद्धत्वं प्रत्यासत्या बाध्यते। न तु बहिरंगासिद्धत्वम् औसंख्यानिकं बाह्यूढ इत्यत्र च ज्ञापितं विप्रकृष्टत्वात्। पयोड इत्यादौ तु बहिरंग परिभाषायाः तत्र एवं एतद् विषये तत्र विचारः आगतः। अग्रे तावत् यः कैयटः कथयति यत् पूर्वत्र सिद्धत्वं प्रत्यासत्या बाध्यते न तु बहिरंग सिद्धत्वस्य अथ च
अत्र बहिरंगा सिद्धत्वम औपसंख्यानिकं बाहुट इत्यत्र ज्ञापितं विप्रकृष्टत्वात् पयोड इत्यादौ च बहिरंग परिभाषायाः प्लुतस्य असिद्धत्वात् प्रात् सिद्धत्व प्रतिपादनात् अत्र विषये उच्यते यत् बाहुट इत्यत्र ज्ञापितं च विप्रकृष्टत्वात् पयोड इत्यत्र तु बहिरंग परिभाषायाः अत्र एवं अत्र विचारः प्रवर्तते। अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।